नमो नमः छात्राः। अद्य वयं सप्तमकक्षायाः दीपकं द्वितीयभागः इति पाठ्यपुस्तकस्य द्वितीयपाठे पञ्चमश्लोकं पठामः। भवन्तः पुस्तके पश्यन्ति खलु? पश्यन्तु श्लोकं। जलबिन्दुनिपातेन क्रमशः पूर्यते घटः स हेतुः सर्वविद्यानां धर्मस्य च धनस्य च धर्मस्य च धनस्य च। अन्वयः अस्ति जलबिन्दुनिपातेन घटः क्रमशः पूर्यते सः सर्वविद्यानां धर्मस्य च धनस्य च हेतुः भवति। यथा निरन्तरं जलस्य बिन्दूनां पतनं भवति तथा जलबिन्दूनां पतनेन रिक्तः अपि घटः पूर्णः भवति। तथैव जीवने निरन्तरम् अभ्यासेन सामान्यः अपि मानवः सर्वप्रकारकं ज्ञानं धर्मं धनं च लभते प्राप्नोति। अतः क्रमशः एव शनैः शनैः एव तस्य सम्पादनम् अस्माभिः करणीयम् इति अस्मिन् श्लोके उक्तम् अस्ति। अग्रिमं श्लोकं पठामः वा? षष्ठः श्लोकः अस्ति, पश्यन्तु। यः पठति लिखति पश्यति परिपृच्छति पण्डितानुपाश्रयति तस्य दिवाकरकिरणैः नलिनीदलमिव विस्तारिता बुद्धिः नलिनीदलमिव विस्तारिता बुद्धिः। अन्वयः अस्ति यः पठति लिखति पश्यति परिपृच्छति पण्डितान् उपाश्रयति तस्य बुद्धिः दिवाकरकिरणैः नलिनीदलम् इव विस्तारिता भवति। अर्थात् भावार्थः अस्ति अस्माभिः आत्मविकासाय स्वस्य विकासाय सर्वथा श्रेष्ठजनानां श्रेष्ठजनैः सह सङ्गतिः करणीयः, वासः च कर्तव्यः, तेषाम् अनुकरणं कर्तव्यं। यतोहि यः निरन्तरं पठति अर्थात् स्वाध्यायं करोति, लिखति पश्यति विविधान् प्रश्नान् करोति, स्वस्य संशयं दूरीकरोति, ज्ञानीजनानाम् आश्रये अर्थात् समीपे तिष्ठति, तस्य बुद्धिः तथैव वर्धते यथा सूर्यस्य किरणैः कमलं पूर्णतया विकसितं भवति। भवन्तः जानन्ति खलु, कमलपुष्पं सूर्यकिरणानां यदा तत्र प्रवेशः भवति तदा पूर्णतया विकसितं भवति। तथैव अस्माकमपि बुद्धिः विकसिता भवति इति एतस्य भावार्थः आसीत्। अग्रिमश्लोकं पठामः वा? अस्तु। प्रियवाक्यप्रदानेन सर्वे तुष्यन्ति जन्तवः तस्मात् तदेव वक्तव्यं वचने का दरिद्रता वचने का दरिद्रता। अन्वयः अस्ति सर्वेपि जन्तवः प्रियवाक्यप्रदानेन तुष्यन्ति। तुष्यन्ति भवन्तः जानन्ति, सन्तुष्टाः भवन्ति। अग्रे पश्यामः तस्य भावार्थम्। अन्वयं पश्यन्तः स्मः। तस्मात् तद् एव वक्तव्यं वचने का दरिद्रता। अर्थात् मधुरभाषणेन सुमधुरभाषणेन वदामः खलु वयं, यदा मधुरभाषणं कुर्मः तदा सर्वेपि प्राणिनः न केवलं प्राणिनः, अस्माकं सर्वाणि मित्राणि माता पिता भ्राता अर्थात् सर्वेपि प्रसन्नाः भवन्ति। स्वाभाविकमस्ति, यः प्रसन्नचित्तेन प्रसन्नतया यः वदति तस्य समीपे जनाः आगच्छन्ति, समीपे तस्य सामीप्यम् इच्छन्ति जनाः। मधुरभाषणेन कापि हानिः नास्ति। अतः सर्वदा मधुरभाषणम् एव करणीयं। मधुरभाषणे कदापि सङ्कोचः न करणीयः, तत्र कदापि सङ्कोचः न करणीयः। अतः वयमपि तथा प्रयासं कुर्मः, यदा अन्यैः सह वार्तालापं कुर्मः आनन्देन प्रसन्नमनसा मधुरभाषया च वदामः, तदा अन्येपि अस्माकं मित्राणि भवन्ति, अस्माकं समीपम् आगच्छन्ति। समीचीनम्? अस्तु,
अग्रिमश्लोकं पश्यामः। आलस्यं हि मनुष्याणां शरीरस्थो महान् रिपुः नास्त्युद्यमसमो बन्धुः कृत्वायं नावसीदति। अन्वयः अस्ति आलस्यं हि मनुष्याणां शरीरस्थः महान् रिपुः अस्ति, शत्रुः अस्ति। उद्यमसमः बन्धुः नास्ति। जनः यम् उद्यमं कृत्वा न अवसीदति। अर्थात् भावार्थः आलस्यं, भवन्तः जानन्ति आलस्यं सर्वेपि प्रायशः जानन्ति एव, छात्राः तु मध्ये मध्ये आलस्यं कुर्वन्ति खलु। अस्तु, आलस्यम् एव मनुष्यस्य नरस्य शरीरे विद्यमानः महान् शत्रुः अस्ति, अर्थात् रिपुः अस्ति, वैरी अस्ति। तद् एव अस्माकं कार्यस्य सम्पादने अवरोधकः, बाधकः भवति, अवरोधं करोति। अतः परिश्रमः एव अस्माकं वास्तविकं मित्रमस्ति। यः परिश्रमं करोति सः कदापि दुःखं न प्राप्नोति, परिश्रमस्य फलं प्राप्नोति एव। अतः वयं सदा परिश्रमिणः भवामः, परिश्रमं कुर्मः, आलस्यं नैव कुर्मः। समीचीनं वा? अग्रिमश्लोकं पठामः। 18 पुराणेषु व्यासस्य वचनद्वयं परोपकारः पुण्याय पापाय परपीडनम्। अन्वयं पश्यामः। 18 पुराणेषु व्यासस्य वचनद्वयम् अस्ति, परोपकारः पुण्याय पापाय च परपीडनम्। अर्थात् भावार्थं पश्यामः। महर्षेः वेदव्यासस्य 18 पुराणानि सन्ति, भवन्तः जानन्ति खलु। 18 पुराणेषु केवलं साररूपेण, मुख्यरूपेण वचनद्वयमस्ति। किमस्ति तद्? परेषाम् उपकारः, परेषाम् अर्थात् अन्येषाम्, अपरेषाम्, अन्ये भवन्ति, तेषाम् उपकारेण पुण्यं भवति। परेषाम् अर्थात् अन्येषां पीडनेन पापं भवति इति अर्थः। अतः अस्माभिः सर्वदा परोपकारः, अन्येषाम् उपकारः करणीयः, न तु पीडनं करणीयम्। अन्येषां यदि पीडनं कुर्मः, पीडां दद्मः अन्येभ्यः, तदा पापस्य अर्जनं भवति। अतः वयं तु तद् न इच्छामः, पापस्य अर्जनं। पुण्यं वयं सम्पादयामः, अतः परोपकारं कुर्मः। छात्राः, वयं यान् श्लोकान् अद्य पठितवन्तः, तेषां सारं स्वजीवने वयं योजयितुम्, अवतारयितुं प्रयासं करिष्यामः। यदा व्यवहारे आनयामः तदा वयमपि श्रेष्ठाः जनाः इव जीवितुं शक्नुमः, वयमपि श्रेष्ठाः भवामः, उदाहरणस्वरूपाः भवामः। अतः निश्चयेन अद्य आरभ्य तस्य प्रयासं करिष्यामः। वदतु संस्कृतं, जयतु भारतम्।